अद्य एतावत्पर्यन्तं प्रशस्तपादभाष्यस्य द्रव्यगुणकर्मणां साधर्मवैधर्म्यप्रकरणम् अस्माभिः पठितम्। तदनन्तरं च द्रव्यपदार्थनिरूपणमिति प्रशस्तपादभाष्यस्य द्वितीयः भागः आरभ्यते। इतारभ्य द्रव्यपदार्थनिरूपणं भविष्यति। अत्रैव अनेके प्रश्नाः अन्यैः कृताः वर्तन्ते, परन्तु अहम् एतत् विस्तरशः पठित्वा तदनन्तरं वयं मूलसूत्राणि यत्र सर्वेषां द्रव्यादीनां पदार्थानाम् एवं पृथिव्यादीनां च लक्षणानि निरूपितानि तत् प्रकरणं पठामः। इदानीम् एकैकशः वैधर्म्यमुच्यते। पदार्थाः सप्त षडित्युक्तं सप्तपदार्थाः अपि निरूप्यते, परन्तु एते द्रव्यादयः ये पदार्थाः तेषाम् एतावत्पर्यन्तं साधर्म्यं वैधर्म्यं निरूपितम्। इदानीं पदार्थानां प्रत्येकम् अर्थात् पृथिवीमारभ्य पृथिवी तावत् द्रव्यविशेषः। द्रव्यमिति किमिति कथने द्रव्याणां पदार्थानां परिज्ञानं न भवति। पृथिवी तावत् द्रव्यविशेषः। एवञ्च पृथिव्यादि द्रव्याणाम् एवं प्रत्येकं पदार्थानां लक्षणानि इदानीं प्रतिपाद्यन्ते। वैधर्म्यं नाम इतरव्यावृत्तको धर्मः वैधर्म्यम्। इतरस्मात् पदार्थात् सजातीयाद्वा विजातीयाद्वा विभाजकः व्यावर्तकः धर्मः असाधारणः धर्मः इति उच्यते, तदेव वैधर्म्यम् इत्यर्थः। विलक्षणः धर्मः यस्य सः विधर्म तस्य धर्मः वैधर्म्यम्, अर्थात् असाधारण धर्मः इत्यर्थः। एवञ्च व्यावर्तकः असाधारणः धर्मः प्रत्येकद्रव्यस्य इदानीम् उच्यते। एकैकशः अर्थात् प्रत्येकं पदार्थस्य इह अस्मिन् प्रकरणे वैधर्म्यं लक्षणम् असाधारणधर्मं धर्मः उच्यते। एवञ्च वैधर्म्यम् इति लक्षणस्य किमर्थं तथा कथनम् इत्युक्ते व्यावर्तिद्योतनाय व्यावर्तकत्वद्योतनाय। धर्मस्य साधर्म्यं भवति चेत् व्यावर्तकत्वं न भवति। सामान्यधर्मः व्यावर्तको न भवति। एवञ्च सामान्यधर्मकथनम् अत्र उद्दिष्टं नास्ति, अपि तु वैधर्म्यकथनं। वैधर्म्यकथनं नाम इतरव्यावृत्तकधर्मकथनं, तच्च असाधारणधर्मकथनम्, अर्थात् तच्च लक्षणमेव। एवञ्च वैधर्म्यमुच्यते इत्यनेन लक्षणमुच्यते इत्यर्थः गृहीतव्यः, यतः लक्षणं व्यावर्तकः धर्मः तदर्थम्। तत्र प्रथमः पदार्थः, यद्यपि द्रव्यं प्रथमः द्रव्यविशेषः प्रथमः पदार्थत्वेन स्वीकृतः। पृथिवीत्वाभिसम्बन्धात् पृथिवीलक्षणम् इदानीम् उच्यते। किमिति? पृथिवीत्वाभिसम्बन्धात् पृथिवी। पृथिवी इति स्वरूपेण ज्ञानमात्रेण पृथिव्याः ज्ञानं न भवति। कश्चित् स्वरूपतः
किमपि पृथिवीविशेषं पश्यति अयं पृथिवी इति जानाति इत्येतावता पृथिवीज्ञानवान् इति नास्ति, पृथिवीं सः जानाति इति नास्ति, सः पृथिवीविशेषं दृष्टवान् तावता अहं घटं दृष्टवान् इत्येतावता पृथिवीं जानामि इति नास्ति। मया कश्चित् रसायनविशेषः दृष्टः इत्येतावता अहं रसायनशास्त्रं जानामि इति नार्थः। रसायनविशेषाणां सर्वसामान्यं जानामि इति नार्थः। अतएव कदाचित् व्यामोहात् अन्यस्मिन् पदार्थे पृथिवी इति भ्रमं प्राप्नुयात्। अतः अथवा इतरं पदार्थं पुरस्कृत्यापि इयं पृथिवी इति व्यवहारं सः कुर्यात्। यथा जलं करकपिण्डं पश्यन् कश्चित्, हिमपिण्डं पश्यन् कश्चित् इदं पृथिवी इति गृह्णीयात्। यदा घनीभूतं भवति, घनीभूतं करकपिण्डं हिमपिण्डं पश्यन् इयं पृथिवी इति भ्रान्तिं प्राप्नुयात्। एवञ्च तादृश भ्रान्तिवारणाय उक्तं पृथिवीत्वाभिसम्बन्धात् पृथिवी। एवञ्च यत्र पृथिवीत्वाभिसम्बन्धो वर्तते, अभिसम्बन्धः नाम समवायः, पृथिवीत्वेन अभिसम्बन्धः यत्र भवति तत्र एव पृथिवी इति व्यवहारः इत्यर्थः। एवञ्च पृथिवीत्वाभिसम्बन्धः, अभिसम्बन्धः नाम दृढः सम्बन्धः, केवलं सम्बन्धो नास्ति, स च दार्ढ्यं दर्शयति, दार्ढ्यं समवायमेव दर्शयति। एवञ्च लक्षणम् इतरस्माद् व्यावर्तयति। लक्ष्यं समान असमानाजातीय व्यवच्छेदो लक्षणार्थः। एवञ्च लक्षणीय पदार्थम् इतरेभ्यः अलक्षणीयेभ्यः इतरेभ्यः पदार्थेभ्यः व्यावर्तयति तल्लक्षणम्। अत्र व्यवहारमात्रं प्रयोजनं नास्ति, लक्षणस्य प्रयोजनम् इतरव्यावर्तिरपि। अतः पृथिवीत्वाभिसम्बन्धेन अपृथिवी पदार्थेभ्यः पृथिव्याः व्यावर्तिः क्रियते। एवञ्च पृथिवीत्वं यत्र अभिसम्बध्नाति, पृथिवीत्वसम्बन्धः यत्र वर्तते, पृथिवीत्वसमवायः यत्र वर्तते, समवायसम्बन्धेन यत्र वा पृथिवीत्वमस्ति सा पृथिवी इत्यर्थः। पृथिव्यां गन्धादि 14 गुणाः सन्ति इति प्रतिपादयितुं कथयति। यद्यपि पृथ्वीत्वं कथं दृश्यते इति प्रश्नः। इदानीं पृथिव्यां पृथ्वीत्वं कथं दृश्यते? अस्तु नाम पृथ्वीत्वं लक्षणं, पृथिव्याः लक्षणं इतरव्यावर्तकं लक्षणं पृथ्वीत्वं जातिः। परन्तु जातिः कथं दृश्यते? पदार्थानां ग्रहणं जातिः कथं दृश्यते इत्युक्ते तत्र प्रमाणत्वेन जातिग्रहणे, पृथिवीत्वजातिग्रहणे प्रमाणत्वेन इमे गुणाः तत्र निरूप्यन्ते। रूपरसगन्धस्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व संस्कारवती पृथिवी। 14 गुणाः पृथिव्यां सन्ति। यद्यपि प्रश्नः प्रत्येकं रूपादिगुणाः पृथिव्यां सन्ति, प्रत्येकमपि रूपादिगुणाः पृथिव्यां सन्ति, परन्तु एते
साक्षात् सूत्रकारेण क्वचित् नोक्ताः। रूपादयः पदार्थ गुणाः पृथिव्यां सन्ति, तथापि सूत्रकारेण पृथिव्याम् अभिमताः गुणाः के सन्ति इति विचारे क्रियमाणे तत्र विस्तरशः भाष्यकारेण उच्यते एते च गुणाः गुणविनिवेशाधिकारे रूपादयो गुणविशेषाः सिद्धाः। यद्यपि तत्र गुण एतेषु पदार्थेषु एते गुणाः सन्ति इति केचन गुणाः कंठतः उक्ताः सन्ति सूत्रकारेण। तत्र रूपादयः केचन सप्तगुणाः निरूपिताः वर्तन्ते। एवञ्च रूपादयो गुणाः रूप रस गन्ध स्पर्श संख्या परिमाणादयः केचन गुणाः पृथिव्यां साक्षात् निरूपिताः सन्ति इति हेतोः ते गुणाः सिद्ध्यन्ते। परन्तु केचन गुणाः साक्षात् पृथिव्यां नैव कंठतः उक्ताः सूत्रकारेण। कथम अभिमताः जाताः इति चेत् तत्र सूचकानि कानिचित् सन्ति। तानि सूचकानि गृहीत्वा अस्माभिः तत्तद् गुणाः एते गुणाः पृथिव्यां सन्ति इति अस्माभिः ज्ञातव्यम्। तदर्थं प्रमाणं दर्शयति सूत्रकारः एते गुणाः रूपादि गुणविशेषाः सिद्धाः। कुत्र गुणविनिवेशाधिकारे द्रव्येषु एते गुणाः सन्ति इति यत्र यस्मिन् प्रकरणे उच्यते तस्मिन् द्वितीयाध्याये उच्यते तत्र रूपरसगन्धस्पर्शाः पृथिव्यां सिद्धाः यतः रूपरसगन्धस्पर्शवती पृथिवी इति साक्षात् तत्र उक्तम्। रूपरसगन्धस्पर्शवती पृथिवी इति साक्षात् कथनेन रूपादिचतुष्टयं पृथिव्याम् अस्ति इति ज्ञायते। इतरे गुणाः नाम दशगुणाः कथं सिद्ध्यन्ति इति प्रश्ने तत्र उत्तराणि कथयति। चाक्षुषवचनात् सप्त संख्यादयः सप्त गुणाः चाक्षुषवचनात्। यद्यपि अत्र कस्मिन् कस्मिन् द्रव्ये कीदृशगुणाः सन्ति इति निरूपणावसरे सूत्रकारेण सर्वे गुणाः पृथिव्यां न प्रतिपादिताः, तथापि प्रकरणान्तरे संख्या परिमाणानि पृथक्त्वं संयोग विभागो परत्वापरत्वे कर्म च रूपि द्रव्य समवायात् चाक्षुषाणि इति सूत्रे चाक्षुषत्वम् उक्तम्। केषां चाक्षुषत्वम् उक्तम्? संख्यादीनां। संख्या चाक्षुषी संख्या चक्षुषा दृश्यते। संख्या परिमाणानि पृथक्त्वं संयोग विभागो परत्वापरत्वे कर्म च एतत् सर्वं चाक्षुषं भवति। कुत्र इत्युक्ते केवलं रूपिद्रव्याधिकरणे यदि एते गुणाः सन्ति तर्हि ते गुणाः चाक्षुषाः भवन्ति इत्युक्तम्। एवञ्च संख्यादीनाम् एतेषां गुणानां चाक्षुषत्वप्रतिपादनेन केन रूपेण चाक्षुषत्वप्रतिपादितं? रूपिद्रव्यवृत्तित्वेन चाक्षुषत्वं प्रतिपादितम्। एते गुणाः यदा रूपिद्रव्यसमवायताः भवन्ति तदानीं चाक्षुषा भवन्ति इति कथनेन किं सूच्यते इत्युक्ते पृथिव्याम् एते गुणाः सन्ति इति ज्ञायते। अन्यथा रूपवत्यां पृथिव्यां संख्यादयः यदि न स्युः तर्हि कथं वा एतेषां चाक्षुषत्वकथनम् इच्येत। अत एव एतेन किं ज्ञायते? एतेषां रूपिद्रव्यसमवाये सति चाक्षुषत्वम् इति कथनेन रूपिद्रव्यसमवायः अस्ति इति ज्ञायते। रूपिद्रव्यञ्च पृथिवी एव। एवञ्च अत्र पृथिवीरूपरूपिद्रव्यसमवायात् एतेषां चाक्षुषत्वम् इति प्रतिपादनेन सूत्रकारस्य पृथिव्याम् एते गुणाः सन्ति इति अभिप्रायः अस्ति इति अस्माभिः ज्ञायते। अत एव चाक्षुषत्ववचनात्
चाक्षुषवचनादित्यस्य एतेषां चाक्षुषत्ववचनात् एतेषां गुणानां संख्यादीनां चाक्षुषत्ववचनात् संख्यादयः सप्त पृथिव्यां सिद्धाः इत्यर्थः। एवं यदि रूपिद्रव्ये ते न सन्ति तत्समवाये तेषां प्रत्यक्षत्वं सूत्रकारेण नोक्तं स्यात्। तदर्थं सूत्रकारेण उक्तं यदि संगमनीयं तर्हि रूपिद्रव्ये पृथिवीरूपद्रूपिद्रव्ये एते गुणाः सन्ति इति अङ्गीकर्तव्यम्। एवमेव पतनोपदेशात् गुरुत्वम्। अग्रे अन्यस्मिन् सूत्रे यद्यपि गुरुत्वस्य विचारः पृथिव्यां नायातः, अद्भि तत्र अन्यत्र क्वचित् संयोगप्रयत्नाभावे संयोगप्रतियत्नाभावे गुरुत्वात् पतनम् इति सूत्रम्। तस्मिन् सूत्रे संयोगप्रतियत्नाभावे संयोगो वा प्रतियत्नः वा यत्र न भवति तत्र पतनं भवति गुरुत्वात् इति कथने पृथिव्यां तावत् पतनं दृष्टं। केन कारणेन पतनं भवति इति सूत्रकारेण उच्यते गुरुत्वात् पतनं भवति इति उच्यते। तर्हि गुरुत्वकारणेन प्रथमं पतनं भवति चेत् पतन संबन्धिन्यां पृथिव्यां गुरुत्वसम्बन्धः तेन उक्तः। यदि गुरुत्वं न स्यात् तर्हि पृथिव्यां पतनमपि न स्यात्। तस्मात् गुरुत्वस्य पतनस्य च कार्यकारणभावकथनेन संयोगप्रतियत्नाभावे गुरुत्वात् पतनम् इति सूत्रेण गुरुत्वपतनयोः कार्यकारणभावकथनेन तयोः समानाधिकरण्यं सूचितं। समानाधिकरणयोः कार्यकारणभावात् एकस्मिन्नेव अधिकरणे कार्यं कारणं च भवति इति अङ्गीकारात् यदि पृथिव्यां गुरुत्वं न स्यात् तर्हि पतनमपि न स्यात् इति युक्त्या गुरुत्वपतनयोः कार्यकारणभावकथनेनैव सूत्रकारस्य अभिप्रायः पृथिव्यां पतनशीलवत्यां पृथिव्याम् अस्ति गुरुत्वम् इति सूचितम्। एवमेव अद्भिः सामान्यवचनाद्रवत्वं सर्पिर्जतु मधुच्छिष्टानां पार्थिवानाम् अग्निसंयोगात् द्रवत्वम् अद्भिः सामान्यम्। अद्भिः सामान्यं जलैः सह जलसामान्यं पृथिव्यां स्वीकृतम्। जलसामान्यं पृथिव्यां स्वीकृतं चेत् कथं स्वीकृतम्? कुत्र इत्युक्ते सर्पिः घृते जतु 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 इति धातुविशेषः मधु उच्छिष्टानां पार्थिवानाम् अग्निसंयोगात् द्रवत्वं भवति तदेव अद्भिः सामान्यम् इति जलस्य पृथिव्याश्च सामान्यनिरूपणावसरे द्रवत्वं तैः स्वीकृतं। सामान्यं जलैः सह जले द्रवत्वम् अस्ति सर्वे अङ्गीकुर्वन्ति। तर्हि तत् सामान्यं भवति पृथिव्या सह इत्युक्ते पृथिव्यामपि तत् सामान्यं भवेदेव। यदि पृथिवी तस्य अधिकरणं न स्यात् द्रवत्वस्य अधिकरणं न स्यात् तर्हि जलपृथिव्योः द्रवत्वं सामान्यं न स्यात्। सूत्रकारेण तु जलपृथिव्योः सामान्यरूपेण द्रवत्वं निरूपितं। तस्मात् पृथिव्याः अधिकरणं द्रवत्वस्य अधिकरणं पृथिवी भवति इति सूत्रकारस्य अभिप्रायः। एवञ्च अद्भिः सामान्यवचनात् द्रवत्वम्। एवम् उत्तरकर्मवचनात् संस्कारः। नोदनाद् आद्यमिषोः कर्म तत्कर्मकारिताच्च संस्कारात् उत्तरम् उत्तरञ्च इति सूत्रकारेण इषोः कर्म नोदनात् आद्यं कर्म इषोः तत्कर्मकारिताच्च संस्कारात् तथा उत्तरम् उत्तरञ्च इति सूत्रकारेण किं प्रतिपाद्यते? इषौ नाम इषुः इति बाणः। पार्थिवद्रव्ये कर्म अर्थात् गतिः भवति खलु। किमर्थं स्वीकृतं तत् बुलेट्
इति उदाहरणम्, आधुनिक उदाहरणं बुलेट् स्वीकर्तुं शक्यते। बुलेट् बहु वेगेन गच्छति, तत्र प्रतिक्षणं कर्म यद् भवति तत्र प्रतिक्षणम् उत्पाद्यमाने कर्मणि एकमेव कर्म इति वक्तुं न शक्यते। प्रतिक्षणं नूतनं कर्म यद् जायते तत् तत्र कारणं पूर्वकर्म इति वक्तुं न शक्यते। तत्र किं कारणं आदिमकर्म प्रति नोदनं कारणं पुष्, परन्तु द्वितीय कर्म प्रति संस्कारः कारणं, वेगः कारणम् इति सूत्रकारस्य अभिप्रायः। तेन किं ज्ञायते, यदि कर्म इषौ अस्ति, बाणे अस्ति, कर्मणः कारणं नोदनं बाणे अस्ति, कर्मणः द्वितीयकर्मणः कारणं संस्कारः अर्थात् वेगरूप वेगाख्य संस्कारः कदापि पृथिव्यामेव स्यात्। यदि पृथिव्यां वेगो न स्यात् तर्हि तज्जन्यं कर्म अपि न स्यात्, परन्तु तज्जन्यं कर्म सूत्रकारेण उच्यते, तत्कर्मकारिताच्च संस्कारात् तथा उत्तरम् उत्तरं च इति। तेन ज्ञायते वेगः पृथिव्याम् अस्ति इति सूत्रकारस्य अभिप्रेतम्। एवञ्च उत्तरकर्म वचनात् संस्कारः, संस्कारः नाम वेगः। क्षितावेव गन्धः, रूपम् अनेक प्रकारकं शुक्ला, क्षितावेव गन्धः, भूमौ एव गन्धः, गन्धः इतरत्र नास्ति। अर्थात् वेग अन्यानि द्रव्यत्वं तावत् जलेप्यस्ति, वेगः जलेप्यस्ति, परन्तु रूपम् अन्यत्राप्यस्ति, रूपिद्रव्य सर्वत्राप्यस्ति, जलेषु जले तेस्यपि रूपमस्ति वायुं त्यक्त्वा। एवञ्च क्षितावेव गन्धः इति गन्धमात्रस्य गणस्य पृथ्वीमात्रवृत्तित्वं सूच्यते। पृथ्वीमात्र एव कारेण क्षितावेव इति कारेण अन्याधिकरणकत्वं नास्ति। क्षितौ इति भू पृथिव्यधिकरणकत्वम् उच्यते। पृथिवी अधिकरणं यस्य गन्धस्य पृथिव्यधिकरणकत्वं, पृथिव्यधिकरणकत्वञ्च गन्धस्य यदस्ति तत् एवकारेण अन्य अनधिकरणत्वम् उच्यते। एवञ्च अन्य अनधिकरणकत्वं पृथिवीतर अनधिकरणकत्वं गन्धस्य इति क्षितावेव गन्धः इति शब्दस्य अर्थः। एवञ्च क्षितिमात्रम् अधिकरणं, क्षितीतरत् नाधिकरणम् इति ज्ञायते। एवञ्च अयमस्य अर्थः। केवल एव अयम् असाधारणः धर्मः इत्यर्थः। क्षितिमात्रे यः गुणः वर्तते, गन्धाख्यो गुणः वर्तते क्षितिमात्रे, अर्थात् क्षितौ एव केवलम् अस्ति, इतरस्मिन् नास्ति, तत् अर्थात् गन्धः असाधारणधर्मः। रूपादयः धर्माः साधारणाः, इतरसाधारणाः भवन्ति। गन्धस्तु क्षितावेव असाधारणधर्मत्वं सूचितम्। सुगन्धिसलिलं, सुगन्धिः समीरणः इति प्रत्ययात् द्रव्यान्तरेऽपि गन्धोऽस्ति चेत् न। कदाचित् दृश्यते खलु इतरद्रव्येष्वपि पृथिवीतरस्मिन् जले वायौ अपि गन्धः अनुभूयते इति चेत् तत्र पार्थिवद्रव्यसंयोगेन तद्गुणोपलब्धेः। पार्थिवद्रव्यं किञ्चिदस्ति, तत्सम्बन्धेन तद्गुणः दृश्यते। कथम् एतत् ज्ञायते? तदभावे अनुपलम्भात्। यत्र यस्यां पृथिव्यां यस्मिन् जले पुष्पसंयोगो नास्ति तस्मिन् जले गन्धः नानुभूयते। यस्मिंश्च वायौ पुष्पादि सुगन्धिद्रव्याणां संयोगो नास्ति तत्रापि संयोगः सुगन्धः नानुभूयते। एवञ्च एतेन किं ज्ञायते? गन्धः एव पृथिव्याः असाधारणधर्मः इति ज्ञायते। रूपम् अनेक प्रकारं शुक्लादि, रूपं पृथिव्यां रूपमस्ति, परन्तु रूपं तावत् सप्तविधं नीलादिभेदात्, शुक्ल नील पीत हरित भेदात् सप्त रूपाणि भवन्ति।
रसः षड्विधः अनेक प्रकारमिति उक्तं यद्यपि अनेक प्रकारम् इत्युक्ते सप्त प्रकारमिति केचन कथयन्ति चित्ररूपम् इत्यपि कैश्चित् अङ्गीक्रियते नाना प्रकाराणि रूपाणि इति वक्तुं शक्यते इति क्वचित् व्याख्यानं दृश्यते सप्त प्रकारेणापि अङ्गीक्रियते अस्तु चित्ररूपम् अङ्गीकुर्वन्ति अथवा नाना रूपाणि अङ्गीकुर्वन्ति तेषां मतेन इदानीम् एतेषु दिनेषु 362 तत्र GSB ग्रीन ब्लू GRB रेड इति त्रयमेव तस्यैव प्रकाराः भवन्ति अन्यानि रूपाणि इति उच्यते परन्तु नाना तत्र विस्तरशः रूपाणां नाना आयामाः सन्ति एतेषां त्रयाणां रूपाणां नाना आयामाः अनन्तानि रूपाणि भवन्ति इति कथयन्ति रसः षड्विधः मधुरादिः गन्धः द्विविधः सुरभिः असुरभिश्च स्पर्शः अस्याः अनुष्णाशीतत्वे इति सति तत् पाकजः अनुष्णाशीतत्वे सति पाकजः स्पर्शः यः भवति सः अनुष्णाशीतः भवति पाकजश्च भवति पृथिव्याम् यद्यपि पृथिव्यां रूपं यदस्ति तत् सर्वप्रकारकं रूपं पृथिव्यामस्ति जलादिषु यद्यपि रूपमस्ति परन्तु सर्वप्रकारकं रूपं नास्ति अपि तु शुक्लरूपमेव अस्ति एवञ्च पृथिव्यां नानारूपाणि व्यक्तिभेदेन सन्ति शुक्ल एकमेव रूपं न इति नास्ति एवञ्च रूपविषये महती चर्चा न्यायकन्दल्यां दृश्यते तत्सर्वं मया नोक्तम् एवञ्च रसः षड्विधः इत्यत्रापि गन्धः द्विविधः वस्तुतस्तु सुरभिः असुरभिः इति गन्धभेदः यः दर्श्यते तत्र सौरभ्यं नाम किम् किं गन्धे स्वाभाविकतया सुरभित्वम् असुरभित्वम् इति जातिः वर्तते वा अथवा केवलं किञ्चिदेषः एकस्य यः सुरभिरिति भासित अपरस्य सुरभिरिति न भासते तर्हि एतत् केवलं व्यक्तिगतः प्रत्ययविशेषो इदानीं यथा सौन्दर्यवत् इदं सुन्दरम् इति भासते किं सौन्दर्यं नाम सौन्दर्यं कुत्र अस्ति सौन्दर्यं वस्तुनि वर्तते चेत् सर्वेषां सुन्दरमेव भासेत यथा नीलरूपं सर्वेषां नीलरूपं तथा किमर्थं न भासते तर्हि सुरभिः असुरभिश्च इति तु केवलं व्यक्तिगत वैयक्तिक एकैकस्यापि व्यक्तेः अनुभवविशेषो वा अनुभवविशेषमात्रेण सिद्ध्यमानः धर्मः तस्मात् जातिविशेषः तस्मात् सुरभिः असुरभिश्च एवं विभागः कथं कर्तुं शक्यते इत्यपि कश्चन सन्देहो जायते परन्तु अनुकूलसंवेदनीयं किञ्चित् प्रतिकूलसंवेदनीयं किञ्चित् अस्ति इत्यत्र तावत् विवादो नास्ति एवञ्च अनुकूलसंवेद इदं मे तत्र कः सुरभिः कः असुरभिः इति न स्यात् परन्तु इदम् अनुकूलवेदनीयम् इति यस्मिन् गन्धे प्रत्ययो जायते तत्सावस्तुरभिः इदम् प्रतिकूलवेदनीयम् इति यस्मिन् गन्धे प्रत्ययो जायते तत् असुरभिगन्धः एवञ्च सौरभ्यम् असौरभ्यं च इति तावत् भेदः वर्तते एव स भेदः निर्दिष्टे पदार्थे निर्दिष्टे गन्धे अयम् असुरभिः इति वक्तुं न शक्येत परन्तु सौरभ्यम् असौरभ्यं च किञ्चित् अस्ति इति अस्माभिः अङ्गीकर्तव्यम् अनुकूलप्रतिवेदनीयत्वम् प्रतिकूलप्रतिवेदनीयत्वम् इति भेदं स्वीकृत्य सौरभ्यम् असौरभ्यं च इति जातिद्वयम् अस्माभिः अङ्गीकर्तुं शक्यते
जातिद्वयं स्यात्, परन्तु तत् स्वाभाविकः वा अथवा केवलं प्रतिव्यक्ति भिद्यते वा इति कश्चन प्रश्नस्तु वर्तते। परन्तु शास्त्रकारेण तावत् एवं व्यक्तिभेदेन गुणभेदः नोक्तः, अपि तु स्वाभाविकः एव जातिभेदः तत्र वर्तते इति अङ्गीकृतं वर्तते। तद्विषये पुनः चर्चां करिष्यामः, अन्यत्रापि एषः विषयो वर्तते। पृथिवी नित्या, सा च नित्या अनित्या च, परमाणुलक्षणा नित्या, काललक्षणा अनित्या। परमाणुलक्षणा इत्युक्ते परमाणुरूपा इत्यर्थः। परमाणुरूपा नित्या अर्थात परमाणुसदृशी या परमाणुरूपिणी या पृथ्वी वर्तते सा नित्या। नित्या नाम ध्वंस अप्रतियोगिनी, यस्य ध्वंसः न भवति तद् नित्य। कार्यलक्षणा अनित्या, सा च स्थैर्याद्यवयव सन्निवेश विशिष्ट अपरजाति बहुत्वोपेता शयनासनाद्यनोक अनेक उपकारकारी च। तत्र कार्यलक्षणा या पृथिवी अस्ति सा च इत्युक्ते कार्यलक्षणा या पृथिवी दृश्यते सा घनत्व शिथिलत्वादि अवयव विशेष सन्निवेश विशिष्टा भवति। पश्यन्तु, कदाचित् घनीभूतं भवति पृथिवी, पृथिवी द्रव्यं घनीभूतं दृश्यते। यथा इदानीम् ऐस् क्रीम् इत्यादिषु घनीभूतत्वमपि अस्ति, किञ्चिदिव तस्य मृदुत्वमपि अस्ति। तेनैव तत् ऐस् क्रीम् खादितुं शक्यते, तस्य रुचिरपि भवति। शय्यायाः मृदुत्वमस्ति, परन्तु तद् शय्यायाः मञ्चः यः वर्तते सः घनीभूतः। एवञ्च तत् स्थिरः भवेत्। मञ्चः स्थिरः न भवति चेत् कोऽपि न क्रीणाति, परन्तु मञ्चस्य उपरि या शय्या अस्ति सा मृदुः भवेत्, शिथिला भवेत्। एवञ्च स्थैर्य शिथिल अवयव सन्निवेश विशिष्टा अपरजाति बहुत्वोपेता। एवञ्च एवम् अपरजातिः बहुविधा अपरजातिरस्ति। एवञ्च कार्यलक्षण पृथिव्यां नानाजातयः अपि अस्माभिः ऊहितुं शक्यन्ते। तेनैव नानारूपाणि पृथिवी वस्तूनि निष्पद्यन्ते। शयनाद्यनेकोपकारकारी, अर्थात् तेनैव अनेक कार्याणि अनेक अर्थक्रियाकार्याणि जायन्ते। अवान्तरजातिकारणेनैव जायन्ते इति अस्माभिः द्रष्टुं शक्यते। परमाणुसिद्धिविषयेपि चर्चा कृता। यतः परमाणुः तावत् कथं सिद्ध्यति, कार्यपृथिवी तावत् अस्माकं पुरस्तात् दृश्यते। एतस्य एतस्याः कार्यपृथिव्याः कारणं किञ्चिदस्ति, तस्यापि कारणं किञ्चित्, तस्यापि कारणम् इति किञ्चित् कारणम् अन्वेषणे परमाणुः सिद्ध्यति। परमाणुः किमर्थं सिद्ध्यति इत्युक्ते, यदि परमाणुः तस्य कार्य पृथिव्याः द्रव्यस्य समाप्तिः यदि न स्यात् तर्हि असमाप्त मूलत्वात् किमपि द्रव्यं न सिद्धेत्। तस्मात् मूलं किञ्चित् क्वचित् विश्रान्तिरपेक्षिता। क्वचित् विश्रान्तिः तावत् यत्र विश्रान्तिरनुभूयते, यस्य परिमाणस्य विश्रान्तिरनुभूयते तदेव परमाणुः इति उच्यते। इति कृत्वा परमाणुः साधनं कृतमस्ति। त्रिविधं चास्याः कार्यम्। पृथिव्याः प्रयोजनं कीदृशं भवति इत्युक्ते त्रिविधं। शरीरेन्द्रिय विषयसम्यकम्। शरीरम् इन्द्रियं विषयम्। अर्थात् प्रपञ्चस्य विभागः दिस् इस् वन् डैमेन्शन्। एकं स्वीकृत्य, अर्थात् अस्माकम् अनुभूतिः इति यद् वर्तते, अनुभवः, अनुभवं पुरस्कृत्य एवं प्रपञ्चस्य विभागत्रयं, पृथिव्याः भागत्रयं कृतम्। तत्र कारणं तावत् अस्माकं विभाजकधर्मः कः, विभाजकधर्मः कः, अत्र एवं रूपेण विभजने किं बीजम् इत्युक्ते एतदेव अस्माकम् अनुभूतिः। पश्यन्तु, शरीरम् अस्माकम् अनुभवस्य स्थानम्, अधिकरणं नाम अनुभवस्य अधिकरणम्। अनुभूतिः आत्मनि जायते, परन्तु आत्मशरीरावच्छेदेनैव आत्मनः अनुभूतिः, भोगः। एवञ्च भोग अवच्छेदकं शरीरं।
भोगस्य साधनम् इन्द्रियं, भोगः नाम अनुभूतिः, अनुभवस्य साधनम् इन्द्रियम्, अनुभव विषयः पदार्थः विषयः, एवञ्च शरीर इन्द्रिय विषयभेदात् प्रपञ्चः विभक्तः। अस्माकं यः अनुभवः जायते प्रतिक्षणं, सः तस्य अनुभवस्य अधिकरणम् आत्मा, अवच्छेदकं शरीरं, इन्द्रियं साधनं, विषयः सर्वे पदार्थाः, बाह्यपदार्थाः सर्वेपि तत्र विषयाः भवन्ति। एवञ्च शरीरेन्द्रिय विषयभेदात् पृथिवी विभज्यते इति अत्र एवं रूपेण भोगं पुरस्कृत्य, भोगः नाम शरीर जीवस्य अनुभवः, अनुभवं पुरस्कृत्य विभागः कृतः। एवञ्च शरीरं पुनः द्विविधं, योनिजम् अयोनिजम्, अयोनिजं च अस्माभिः दृश्यते। योनिजशरीराणि दृश्यन्ते, केनचन अयोनिजानि, यथा अंडादिजातानि। अयोनिजम् अनपेक्ष्य शुक्लशोणितं देवर्षीणां शरीरं धर्मविशेषसहितेभ्यः अनुभ्यः जायते। केषाञ्चित् शरीरं साक्षात् जायते, तत्र योनिजः न भवन्ति। तत्र कथं भवति इत्युक्ते धर्मविशेषसहितः, तेषां पुण्यादिविशेषात् अणुभ्यः साक्षात् शरीरोत्पत्तिर्जायते, तत्रापि अयोनिजत्वं भवति। क्षुद्रजन्तूनां यातनाशरीराणि अधर्म सहितेभ्यः अणुभ्यः जायन्ते, यथा वृश्चिकादीनां निर्माणम् अथवा मशकादीनां निर्माणं भवति। शुक्रशोणितसन्निपातजं योनिजं, शुक्रशोणितेन तत्र स्त्रियः गर्भे शरीरोत्पत्तिः या जायते तत् योनिजं शरीरं। तद्विधं जरायुजम् अंडजं च, जरायुजं किंचित् भवति, अंडजं किंचित् भवति। मानुषं मृगपक्षूणां जरायुजं, पक्षिसरीसृपाणाम् अंडजम्, अंडं भवन्तः जानन्ति, प्रथमम् अंडं बहिरागच्छति, अंडे शरीरोत्पत्तिर्जायते। मानुषादीनां तावत् गर्भे शरीरोत्पत्तिः, जरायुः इत्युक्ते गर्भे शरीरोत्पत्तिः ततः बहिरागच्छति। एवं योनिजं जरायुजम् इत्येव क्रमेण योनिजानां भेदः पृथिवी शरीरादिभेदाः कथिताः। एवञ्च आहत्य प्रपञ्चनिरूपणं, पृथिवी प्रपञ्चनिरूपणम् अनेन क्रियते। कथम् उत्पत्त्यादिकं जायते इति, पृथिवी अत्र केचन प्रश्नाः पूर्वं पृष्टाः भवन्ति, अतः तान् प्रश्नान् अहम् इदानीं स्वीकरिष्यामि। तदनन्तरं पुनः केचन प्रश्नाः पूर्वं मया उत्तरिताः, तथापि अत्र यथा इदानीं गुरुत्वद्रवत्वसंस्काराणां प्रमाणानि न स्पष्टानि, तदुक्तं मया। रूपादि एकादशसु प्रत्यक्षं पतनलिङ्गकम् अनुमानं गुरुत्वे, एवं कार्यलिङ्गकनुमानं संस्कारः, संस्कारे एवं संस्कारे वेगे कार्यलिङ्गकमनुमानं कार्यं दृष्ट्वा, अर्थात् इशौ या यत् कर्म जायते तेन तस्य व्यवस्था कर्मान्तरेण तस्य उत्पत्तिर्न भवति इत्यतः तस्य तत्र वेग एव कारणम् इति, वेगे तावत् प्रमाणं, कार्यमेव लिङ्गं, तत्र तदेव प्रमाणं। वस्तुतः मीमांसकविषये पृष्टमासीत् प्रश्नः। एवं मीमांसकमते गतिसन्तान एव वेगव्यवहारहेतुः, अर्थात् गत्यन्तरं प्रति गतिसन्तानः कारणमिति कथयन्ति। पूर्वगतिसन्तानेन उत्तरगतिः, एवञ्च कर्मणा एव कर्म जायते इति तेषां मतं, कर्मणा कर्म जायते इति तेषां मतं। मीमांसकमतं वेदस्य
नैयायिकैः उच्यते, वैशेषिकैरुच्यते कर्मणा कर्म न जायते, अपि तु वेगे प्रथम कर्म नोदनादिना जायते, द्वितीयादिकर्म कर्मणा न जायते अपि तु वेगेन जायते इति नैयायिका वैशेषिकाणां मतं। मीमांसकास्तावत् गतिसन्तानः, पूर्वगतिसन्तानः इत्युक्ते क्रिया एव क्रियान्तरं जनयति इति तेषां मतम्। अतः अयमेव भेदः। पूर्वं मया उक्तं तत् अहं विचिन्त्य कथयामि इति इदानीं तत् निरूपितम्। अनन्तरं द्वितीयः प्रश्नः, प्रशस्तपादभाष्ये खितावेव गन्धः रूपमनेकप्रकारं शुक्लादि इत्यस्ति। तत्र किरणावल्यां तावत् शुक्लादिकमेव सामान्यं नास्ति, कुतस्तदवान् अदवान्तर तारतम्यम् एकैका एव हि शुक्लारुणादिरूप व्यक्तयः नित्याः अपि अनित्याभिः द्रव्यव्यक्तिभिर्व्यज्यन्ते, तारतम्यं तु अमीषाम् भवति। आश्रयमिश्रितया यथा यथा हि धवले कृष्णद्रव्यस्य अनुप्रवेशः तथा तथा तारतम्यावभासः इति उक्तम्। तेषाम् आश्रयस्थितावपि पावकसंयोगात् पूर्वरूपनिवृत्तिः उत्तररूपोत्पत्ति उत्पादश्च न स्यात्। अनेकव्यक्तिसमवेतस्य निरसितस्य नित्यस्य सामान्यास्पदत्वं नोत्पद्यते। अस्तु शुक्लादिकं सामान्यमेव इति चेत् न। गोत्वादिना परस्पर परापरभावानुपपत्तौ जातिसङ्करप्रसङ्गात्। अत्र शुक्लादिकमेव सामान्यं, शुक्लत्वादि सामान्यम् अर्थात् शुक्लत्वादि जातिविशेषः अस्माभिः अङ्गीकृतः, तेन निर्दिष्टरूपाणि सन्ति इति अङ्गीकर्तव्यं। शुक्लत्वं, नीलत्वम् एवं 7 रूपाणि सन्ति इत्येव अङ्गीकर्तव्यं। नास्ति चेत् एवं अवान्तरजातयः अङ्गीकर्तुं नैव शक्यन्ते। आक्षेपः कुत्र इत्युक्ते, आक्षेपः कैश्चित् शास्त्रकारैः उच्यते शुक्लत्वादिकं सामान्यमेव नास्ति, कुतः तदवान्तरतारतम्यम्। एवञ्च शुक्लत्वादि तारतम्यं जातिरस्ति चेत् तत् पुनः तारतम्यं स्वीकर्तुं शक्यते तत्र तारतम्यभावेन, परन्तु यतः परापरत्वेन व्यवस्था कर्तुं शक्यते, परन्तु शुक्लत्वादिकमेव नास्ति इति कथयन्ति। एकैका एव हि शुक्लारुणादिरूपव्यक्तयः नित्याः अपि अनित्याभिः द्रव्यव्यक्तिभिः अभिव्यज्यन्ते। तेषां भावः अयमस्ति, शुक्लादीनि रूपाणि एव नित्यानि, ते अनित्यद्रव्याणां सम्बन्धेन उत्पन्नानि दृश्यन्ते। शुक्लत्वमिति जातिः नित्या इति स्वीकृत्य तादृश जातिमत् रूपम् अनित्यमिति अङ्गीकर्तव्यं। तदपेक्षया शुक्लरूपमेव, शुक्लनीलादिरूपमेव नित्यं स्वीक्रियतां। तादृश नित्यशुक्लरूपादीनां यदा द्रव्यसम्बन्धो जायते तदानीं तेषाम् उत्पत्तिर्दृश्यते इत्यङ्गीक्रियते इति तेषां। यथा यथा धवले कृष्णद्रव्यस्य अनुप्रवेशः तथा तथा तारतम्याभासः, एवञ्च यथा यथा द्रव्यसम्बन्धो जायते तथा तथा तारतम्यं भासते इति कल्प्यताम्। तारतम्यं कथं भवति इति चेत् आश्रयाः यदा उत्पन्नाः भवन्ति, नाना आश्रयाः यदा भवन्ति तदानीं रूपेपि तारतम्यं भासते इति स्वीक्रियताम् इति चेत् तदयुक्तम्। तेषाम् आश्रयस्थितावपि पावकसंयोगात् पूर्वरूपनिवृत्तिः उत्परोत्पत्तादश्च न स्यात्। वस्तुस्तु एवं नास्ति। पश्यन्तु, कदाचित् द्रव्यं तिष्ठति, एकस्मिन्नेव द्रव्ये घटे पूर्वं रूपं नश्यति, उत्तररूपम् आयाति। अनेन किं ज्ञायते? आश्रयः नित्यः, तत्र रूपादिकं अनित्यं जातम्। एतत् कदापि न स्यात्। यथा भवतां मते रूपमेव नित्यं, यद् रूपं नित्यं, नित्यरूपस्य अनित्यद्रव्यसंयोगेनैव रूपं तत्र जातम् इति भाति, तेनैव व्यवस्था इति भवद्भिरुच्यते। परन्तु इदानीं तथा वक्तुं न शक्यते। द्रव्ये स्थिते रूपरिवर्तनं यत्र जायते तत्र एवं व्यवस्था एव भवद्भिः कल्पयितुं शक्यते, यदि शुक्लादिरूपस्य नित्यत्वं स्वीक्रियते। तस्मात्
शुक्लादिरूपाणाम् अनित्यत्वं स्वीकर्तव्यं, शुक्लत्वादीनां सामान्यानां जातीनाम् नित्यत्वम् अङ्गीकर्तव्यम् इत्येव व्यवस्था करणीया इति तन्मते समाधानम् उक्तम्। अस्तु शुक्लत्वादिकं सामान्यमेव इति अङ्गीक्रियते चेत् न गोत्वादिना परापरभावानुपत्तौ जातिसङ्करप्रसङ्गात्। अस्तु शुक्लत्वादिकं तारतम्यम् इति स्वीक्रियते चेदपि व्यवस्था तावत् परापरभावव्यवस्था तत्र कर्तुं न शक्यते। किमर्थं? गोत्वादिना सङ्करात् तत्र तारतम्यं अत्र समाधानं नोक्तं वस्तुतः इति अत्र पूर्वपक्षमात्रं भवता निरूपितं। वस्तुतः इतः परं समाधानमस्ति। गो एवं शुक्लत्वादीनां जातित्वाङ्गीकारेपि शुक्लत्वादिजातीनां गोत्वादिना साङ्कर्यं भवति इत्यतः एतेषां जातित्वं नाङ्गीकर्तुं शक्यते इति आक्षेपः। कथम्? एकमुक्तं शुक्लत्वादिनां सामान्यत्वं नास्ति, इदानीम् अङ्गीकृतं सामान्यत्वम् अङ्गीक्रियतां, तथापि गोत्वादिना साङ्कर्यं शक्यते। गोत्वं विहाय शुक्लत्वम् अगवी पदार्थे, शुक्लत्वं विहाय गोत्वं कृष्णे गोवी, तयोः समावेशः शुक्लगवी साङ्कर्यं जातं। तेन साङ्कर्यकारणतः शुक्लत्वादिनां जातित्वं स्वीकर्तुं न शक्यते इति आक्षेपः। एतस्य आक्षेपसमाधानं तावत् तत्र नास्ति, तदस्त्येव। एवञ्च वस्तुतः शुक्लरूपादीनां मध्ये विद्यमानशुक्लत्वस्य गोत्वस्य च साङ्कर्यमेव वक्तुं न शक्यते। किमर्थम् इति चेत् शुक्लत्ववत् शुक्लत्वे गोत्वं नास्ति। शुक्लत्वं यत्र अस्ति शुक्ले रूपे अस्ति, तत्र गोत्वं नास्ति, तथा साङ्कर्यं वक्तुं न शक्यते। यदि शुक्लत्वं साक्षात् गवि स्यात् तर्हि शुक्लगवि तयोः साङ्कर्यं वक्तुं शक्यते। शुक्लत्वं तावत् रूपे अस्ति, एवञ्च रूपे विद्यमान शुक्लत्वादीनां जातीनां गोत्वसाङ्कर्यं वक्तुं न शक्यते इति समाधानं कर्तुं शक्यते। एतावता अद्यतन प्रबन्धस्य अन्तिमप्रश्नः स्पर्शः अनुष्णाशीतत्वे च पाकजः। अत्र प्रश्नः मणिवज्रादिषु गन्धस्य अनुपलब्धेः पृथिवीतरत्वाशङ्का प्रसङ्गे किरणावकरैः समाधानं दत्तं यत् पाकजरूपसहचरिततया गन्धम् अनुमेयं मणिवज्रादिषु। एवं पृथिव्याम् अनुष्णाशीतस्पर्शप्रकरणे किरणावलिकारणोक्तसमाधाने तयेव युक्त्या अनुष्णाशीतस्पर्शे तेजोगत औष्ण्य जलगत शैत्यस्य साम्यावस्थानुमाने अनुष्णाशीतत्वे सिद्धे किमर्थं पार्थिवस्पर्शस्य कल्पना? When the order was absent in diamond and stone, the same author said that even though the order is not perceived in them, it has to be inferred because of the co-occurrence of the Pakajarupa. Yes. So even in absence of order, by inference, order was established in stone, etc. By the same logic, even if water and fire may not be perceived in the non-hot and non-cold touch, why can we not infer the existence of water or fire in equal quantity in the present case? वस्तुस्तु अयं विचारः अस्ति। वस्तुतः पृथिवी एवं भवता उक्तम् अनुष्णाशीतस्पर्शः यः अस्ति तत् किमर्थम् अन्यत्रापि अर्थात् पृथिव्यां स्पर्शेव मास्तु, पृथिव्यां स्पर्शाभावेपि उष्णस्य जलस्य
ते सह सम्बन्ध ईक्वल समान सम्बन्धमात्रेण अनुष्णाशीतस्पर्शः कल्पयितुं शक्यते इति। परन्तु यस्यां पृथिव्याम् उदाहरणं लोहादिषु जलसम्बन्धोऽपि नास्ति, अग्निसम्बन्धोऽपि नास्ति, तत्र अनुष्णाशीतस्पर्शः अनुभूयते। तर्हि स्पर्शस्तावत् अनुष्णाशीतत्वं त्यज्यतां स्पर्शस्तावत् अस्ति, साक्षात् समवायसम्बन्धेन स्पर्शस्तावत् अस्ति इति अङ्गीकर्तव्यम्। समवायसम्बन्धेन स्पर्शेव नास्ति चेत् अन्यद्रव्यगतस्पर्शः एतेन पृथिव्याम् अनुभूयते इति कथनं बहु दुःशकं। पृथिव्यां तावत् रूपवद्द्रव्ये यत् ग्रहणादिकं भवति तत्र स्पर्शो नास्ति, अन्यगतस्पर्शः अत्र अनुभूयते इति कथनं बहु साहसं भवति। अस्माभिः अनुभूयते पृथिवी द्रव्याणि स्पृश्यन्ते अस्माभिः, द्रव्यग्रहणमपि स्पर्शेन रूपेणापि भवति इति स्वीक्रियते। तस्मात् अनुष्णाशीतस्पर्शः अन्यद्रव्यसम्बन्धेन भवति इति सर्वत्र अङ्गीकारापेक्षया लाघवम् अनुष्णाशीतस्पर्शे अत्रैव साक्षात् अस्ति इति कथनं लाघवम् इति माति। तस्मात् अनुभवः लाघवम् इत्युभयं मतं स्वीकृत्य यद्यपि केवलं लाजिक् सर्वत्रापि न प्रवर्तते। एवं रीत्या अनुमानेन तत् साधयितुं शक्यमिति सत्यं, परन्तु अनुमानेन साधयितुं शक्यमस्ति इति तावता प्रत्यक्षसिद्धं वा लाघवमतेन सिद्धं वा त्यक्त्वा अस्माभिः शास्त्रकारैः सर्वम् अङ्गीकर्तुं न शक्यते इति अत्र तात्पर्यमिति भाति। अस्तु, तर्हि एतावता प्रबन्धेन अद्यतन प्रकरणं समाप्तम्। अत्र एकेपि प्रश्नाः सन्ति चेत् भवन्तः प्रष्टुमर्हन्ति। अस्तु, तर्हि कोऽपि प्रश्नः नास्ति इति कृत्वा अद्यतन पाठं समापयामः। धन्यवादः। नमो नमः सर, धन्यवादाः।